ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 63तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 63तमे पाठे सर्वादौ तावत् विश्वग्देवयोश्च टेरद्रञ्च तावत् प्रत्यये इति यत् सूत्रं तस्मिन् सूत्रे अप्रत्यये इति यद्दलम् अथवा इति यत् पदं तस्य पदस्य प्रयोजनम् अस्माभिः विस्तरेण तत्र विचारितम्। तत्र आदौ तु अप्रत्यये इति किं तत्र विश्वव्यञ्जनम् इत्यादौ अपि अद्रे आदेशः न स्यात्, यतो हि प्रत्ययान्तः अञ्चौ धातुः अत्र उत्तरपदत्वेन दृश्यमानः वर्तते। परन्तु तादृशः अर्थः तु उत्तरपदे इति अधिकारादेव लब्धो भवति, यद् अञ्च् रूपः एव धातुः पदत्वेन यदा भवति तदा तादृशे उत्तरपदे सत्येव तत्र अद्रे आदेशः भवति। अञ्चरूपः नाम अच् इति रूपः, नाम प्रत्ययान्तता तस्य न स्यात् इति चेत् अप्रत्यये इति तर्हि किमर्थम् इति चेत् तत्र तदेव नाम उक्तं यत् अप्रत्ययग्रहणं ज्ञापयति अन्यत्र धातुग्रहणे तदादिविधिः भवितुम् अर्हति अथवा भवति इति। तेन अयस्कारः इत्यादयः प्रयोगाः सिद्ध्यन्ति। अतः कृगमिकंसे इत्यादिना तत्र सत्वं भवत्येव। तत्र समासस्य इत्यनेन उत्तरपदे इति अर्थलाभः भवति। तेन कृरूपे उत्तरपदे परतः एव सत्वं स्यात् इति अर्थः तत्र उत्पन्नः भवति। परन्तु प्रकृते नाम विश्वग्देवयोश्च टेरद्रञ्च तावत् प्रत्यये इति सूत्रे अप्रत्यये इति ग्रहणसामर्थ्यात् तत्र नाम अन्यत्रापि नाम एतत् स्थलातिरिक्तस्थले अतः कृगमि इत्यादिषु तत्र तन्नाम तदादिविधिः भवितुं भवति इति। अतः प्रत्ययादेः अपि ग्रहणं कार् इत्यादीनामपि ग्रहणम् अयः कार् इत्यादिषु सत्वार्थं भवति इति। इदम् अत्र अप्रत्यये इति ग्रहणं व्यर्थं सत् ज्ञापकं भवति। तदनन्तरम् उदईत् इति सूत्रं पठितं। ततः पूर्वं तत्र उदङ् उदञ्चः इत्यादीनि रूपाणि साधितानि। शसादौ अचि तत्र उदईत् इति सूत्रं पठितं। तत्र उच्छब्दात् परस्य लुप्तनकारस्य अञ्चतेः भस्य अकारस्य ईत् स्यात् इति अर्थः दृष्टः। तदेव तर्हि अचः अकारस्य भरूपस्य अकारस्य नाम अकारस्य ईदादेशे सति उदीचः उदीचा उदग्भ्यां नाम तदेव भत्तुं यत्र यत्र लब्धं तत्र इदम् ईत्वं विहितमेव। भ्यामादौ तु नाम अनजादौ विभक्तौ तु उदग्भ्याम् उदग्भिः इत्यादीनि रूपाणि अन्यानि अपि दृष्टानि। ततः समः समे इति सूत्रम् अग्रे अस्माभिः पठितम्। तत्र अप्रत्ययान्ते अञ्चतौ परे समः समिरादेशः स्यात् इति अर्थः अस्माभिः पठितः सूत्रस्यास्य। तर्हि समि इति आदेशे सति नाम सर्वत्रापि अयं समि आदेशः, सर्वत्र नाम सर्वस्यां विभक्तौ सर्वस्मिंश्च प्रत्यये परतः अयं समिरादेशः भवत्येव। अतः सम्यङ् सम्यञ्चौ सम्यञ्चः समीचः समीचा इत्यादीनि उदाहरणानि तत्र साधितानि।
किञ्च सहस्य सध्रिः इति अग्रे सूत्रम् अस्माभिः पठितं। तत्र सः इत्यस्य स्थाने सध्रि इति आदेशः भवति कदा अप्रत्ययान्ते अञ्चतौ परे, सः इत्यस्मात् परतः अप्रत्ययान्तः अञ्च धातुः अस्ति यदि तर्हि, अतः तत्र सध्रिम् इति रूपं साधितं। सध्रिं सध्रिञ्चौ सध्रिञ्चः इत्यादीनि रूपाणि तत्र अस्माभिः साधितानि। सः यः गमनं करोति, साकमेव यः चलति, गतिं करोति, सः सध्रिन् भवति। ततः तत्र अग्रे सूत्रमस्माभिः पठितं तिरसस्तिर्यलोपे इति। तस्य अर्थः दृष्टः। अलुप्ताकारे अञ्चतौ अप्रत्ययान्ते, यदा अस्य लोपः अकारस्य न जातः भवति तादृशे अप्रत्ययान्ते परे तिरसस्तिर्यादेशः स्यात्। अपि च अञ्चतेः लोपः कदा न जातः भवति, अकारस्य यदा परतः अजादिः विभक्तिः न भवति, अथवा भत्वाय यदा अवसरः न लभ्यते अस्य सर्वनामस्थानप्रत्ययादौ अथवा तत्र भ्यामादौ च। एवं खलु। तर्हि तिरि इति इकारान्तः आदेशः एतेन उच्यते। तिरसस्तिरि यलोपे इति, नैव तिरसस्तिरि अलोपे, तिरसस्तिर्यलोपे इति। ततः तिर्यं तिर्यञ्चौ तिर्यञ्चः तिर्यञ्चं तिर्यञ्चौ तिरश्चः तिरश्चा तिर्यग्भ्याम् इत्यादीनि रूपाणि तत्र अस्माभिः साधितानि। अस्मिन्नेव क्रमे तत्र व्याख्यायाः नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः च इत्थं दृष्टाः। तिरसस्तिर्यलोपे तिरिति लुप्तप्रथमाकम् अञ्चतावप्रत्यये इति अनुवर्तते। न विद्यते अचः इत्यल्लोपो यस्य सः अल्लोपः तस्मिन्निति विग्रहः। तदाह अलुप्तेत्यादिना तिरिङिति तिरः अञ्चति इति विग्रहे क्विन्नादि। तिरसस्तिर्यलोपे तिरसस्तिर्यादेशे यण् तिरश्च इति शसादावचि अचः इत्यल्लोपसत्वा न तिर्यादेशः सस्य श्चुत्वेन श इति भावः इति एतावान् विषयः अस्माभिः तत्र गते पाठे पठितः। एवञ्च अयम् अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्यास्य 63तमः पाठः सम्पन्नः। अधुना तावत् अद्य तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य 64तमः पाठः, चतुष्षष्ठो वा पाठः भवति तत्र आरब्धः। तत्र अग्रे शब्देषु एव वयं स्मः, तद्विषये एव अग्रे पठनीयम् अस्ति। कथयति पूजार्थात् अञ्चुधातोः क्तिनि अनिदिताम् इति न लोपे प्राप्ते। एवं खलु। क्तिनि क्षन्तव्य क्तिनि इति न क्विनि। एतावता अस्माभिः अञ्चुधातुसम्बद्धानि यानि उदाहरणानि दृष्टानि तानि तस्य गत्यर्थं पुरस्कृत्य साधितानि। एवं खलु। अञ्चुगतिपूजनयोः इति वर्तते खलु। तत्र पूजार्थे केचन विशेषाः वर्तन्ते, तान् विशेषान् स्वयमेव सूत्रकारः कथयन् अस्ति। सम्यक्। तर्हि पूजार्थात् अञ्चुधातोः क्विनि अनिदिताम् इति न लोपे प्राप्ते, नाम अनिदिताम् इत्यनेन न लोपः प्राप्तः भवति। प्राङ्प्राञ्चौ प्राञ्चः इत्यादीनि रूपाणि साधनीयानि वर्तन्ते। प्राङ्प्राञ्चौ प्राञ्चः इत्येतत् सदृशानि कानिचन रूपाणि पूर्वमपि साधितानि वर्तन्ते, परन्तु तत्र साधितेषु रूपेषु प्रकृते च साधितेषु रूपेषु कः व्यत्यासः
इति सर्वाणि रूपाणि यदा साधयिष्यन्ते तदा विषयः स्पष्टतां यास्यति। भवतु नाम आम्, तर्हि तत्र सूत्रं वयमादौ पठामः। नाम तत्र अनिदितां हलुबधायाः इति एतस्य तत्र निषेधविधायकं सूत्रम् अग्रिमम् अस्माभिः पठ्यते। तत्र प्र अञ्च क्विन् इति स्थितिः भवति। सूत्रमारभ्यते। प्र अञ्च क्विन् इत्यवस्थायां प्र अञ्च इत्यत्र यः नकारः तस्य अनिदितां हलोपधायाः इत्यनेन पूर्ववत् लोपः प्राप्तः। परन्तु प्रकृते इदानीम् अग्रिमसूत्रेण तस्य निषेधः अस्ति उच्यमानः। सूत्रं वर्तते एवं नाञ्चेः पूजायाम् इति। तत्र नाञ्चेः इति नैव न इति प्रथमं पदं भवति। सत्यं, नाञ्चेः इति न तद् अव्ययपदं भवति, निषेधवाचकम्। अञ्चेः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। पूजायाम् इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। आहत्य त्रीणि पदानि अस्मिन् सूत्रे भवन्ति। तत्र व्याख्याता कथयति अनिदिताम् इति सूत्रात् उपधायाः क्ङिति इत्यनुवर्तते। नाम अनयोः द्वयोः पदयोः अत्र अनुवर्तनं भवति। स्नान्नलोपः इत्यतः नलोपः इति अनुवर्तते। तत्र न इति लुप्तषष्ठीकं, नाम स्नान्नलोपः इत्यत्र न इति लुप्तषष्ठीकं भवति। लोपः इत्यपि अनुवर्तनीयः। कथयति तदाह पूजार्थस्य इत्यादिना। मूले पश्यामः किं कथयति। सूत्रार्थं मूले पूजार्थस्य अञ्चतेः उपधायाः नस्य लोपः न स्यात् इति। नाम पूजार्थः यः धातुः वर्तते, पूजार्थस्य अञ्चतेः, नाम पूजार्थकः यः अञ्चु गतिपूजनयोः इति पूजार्थकोऽपि वर्तते खलु धातुः, उपधायाः नस्य लोपः न भवति, तस्य नकारस्य लोपः न भवति इति भावः। कथयति व्याख्याता पूजायाः गम्यत्वे सति एवं पूजायाः गम्यत्वे सति। नाम पूजा यदा गम्यमाना भवति तदा, पूजा नाम सम्माननं, कस्मैचित् आदरप्रकटनं, कस्यचित् कृते आदरप्रकटनम्, एवं खलु। तच्च वयं नाम अस्मिन् विषये, नाम अत्र पूजार्थविषये यदि कश्चन इतोपि विशेषः स्यात् तं विशेषं व्याख्याता अग्रे कथयिष्यत्येव। तद् अनुपदमेव वयं स्फुटीकरिष्यामः, स्पष्टीकरिष्यामः। भवतु अग्रे तद् कथयन्नेव अस्ति, पश्यामः। पूजायाः गम्यत्वे सति कथयति न तु अत्र अञ्चुधातोः पूजार्थत्वमेव इह विवक्षितम्। अस्मिन् वाक्ये इह इति नापेक्षितं, द्विरुक्तिः जायते। अतः तत्र पादटिप्पणिकारोऽपि कथयति, परन्तु विषयः सामान्यः, सर्वेण अपि ज्ञातुं शक्यः। यतोहि अत्र इह इत्यनयोः समानः एव अर्थः। अतः न तु अत्र अञ्चुधातोः पूजार्थत्वमेव विवक्षितम् इति वा वाक्यं वक्तव्यमिदं व्याख्यायाः, अथवा न त्वञ्चुधातोः पूजार्थत्वम् एव इह विवक्षितम् इति वा वक्तव्यम्। अस्तु, अयं लेखनगतः दोषः। अस्तु, न पूजार्थत्वम् एव इति न शङ्कनीयम्, एवं खलु। कथयति अतएव अञ्चितं गच्छति इत्यत्र न लोपो न इति। अञ्चतेः अत्र समाधानम् अर्थः।
नाम अन्ये अपि अर्थाः सन्ति इति भावः। पूजार्थस्तु अस्ति एव, परन्तु अन्येपि अर्थाः सन्ति। अञ्चितं गच्छति, एवं खलु। गच्छति, समाहितः भूत्वा गच्छति इति गम्यते। समाधानम् इति अर्थोऽपि वर्तते अञ्चु धातोः। समाहितः भूत्वा गच्छति, समाधानं सम्प्राप्य गच्छति इति भावः। कथयति समाधानञ्च अव्याकुलत्वम् इति। व्याकुलता जायते खलु अन्तः। यदि कोऽपि प्रश्नः अथवा काचित् जिज्ञासा अन्तः उत्पन्ना भवति, तर्हि यः जिज्ञासुः भवति तस्य अन्तः व्याकुलता भवति सर्वदापि ज्ञातुं, मया ज्ञातव्यम्, अस्य सिद्धान्तः कः, अथवा अस्य तत्र तन्नाम समाधानं किम्। अतः समाधानं नाम अव्याकुलत्वं, तस्य जिज्ञासायाः शमनम् अथवा समस्यायाः निवृत्तिः। कथयति अव्याकुलं गच्छति इत्यर्थः। कथयति अव्याकुलगमने च पूजा गम्यते। अव्याकुलगमनं यद् वर्तते तत्र पूजार्थः गम्यते इति पश्चात् कथयन् अस्ति। नाम कस्यचित् एवं रीत्या समाधानं विधाय तस्य तोषणं कृत्वा तस्य अव्याकुलत्वस्य अपाकरणं, सापि एकप्रकारतया पूजा एव वर्तते। नाम प्रकृते किं वक्तुम् इच्छति नाम, प्रकृते अस्मिन् सूत्रे नाञ्चैः पूजायाम् इति पूजा इत्यनेन साक्षात् पूजार्थः नाम सम्माननरूपः यः वर्तते स एव नास्ति। अत्र पूजा इत्यनेन समाधानम् इत्यपि अर्थः गृहीतुं शक्यः इति भावः। नाम पूजा इति अर्थस्य एव कश्चन तत्सदृशः तत्तुल्यः एव भिन्नः कोटिः इयं का समाधानरूपिणी। कथयति न तु अञ्चतेः एव सः अर्थः इति। अञ्जोनपादाने इति सूत्रभाष्ये कैयटयोः स्पष्टम् इति। नाम तदेव नाम अञ्चतेः एव सः अर्थः कः? तदेव अव्याकुलत्वम् अथवा समाधानम् इति अञ्चोनपादाने इति सूत्रे भाष्ये कैयटयोः स्पष्टं। तत्र भाष्ये कैयटे च काचित् चर्चा अत्र विहिता वर्तते। तर्हि अञ्चतेः एव इति नाम अञ्चतेः एव इति सः अर्थः न इति नाम अन्यः कश्चन धातुः तस्यापि अयम् अर्थः स्यात् इति सद्यः अत्र विद्यमाना या पङ्क्तिः अस्ति तां पङ्क्तिं दृष्ट्वा ज्ञायते। भाष्ये तु कः सिद्धान्तः कथम् उक्तः इति तत्रैव अस्माभिः इतोपि आधिक्येन स्पष्टीकरणं प्राप्तव्यम्। एवं खलु। तदिदञ्च स्पष्टीकरणम् अस्माभिः कदाचित् अग्रे ज्ञायेत इतोपि स्फुटतया विस्तरेण, अथवा सद्यः चेत् तर्हि भाष्यम् उद्घाट्य द्रष्टव्यं भवतु। नाम सद्यः तर्हि वयं प्रकृते पूजार्थं नाम एतावता यत् व्याख्यातुः वचनं यत् पठितं तत्र पूजा नाम तदेव सामान्यतया प्रसिद्धः व्यवहारः अथवा प्रसिद्धः अर्थः पूजा इति शब्दात् गृह्यते। तं पुरस्कृत्य वयं प्रवर्तामहे। समाधानम् इत्यपि अत्र अर्थः स्वीक्रियते। अत एव अञ्चितं गच्छति इत्यादिषु न लोपः न भवति इति नाम तत्र क्तप्रत्यये परतः इति तत्र इदमपि मनसि स्थापयामः। कदाचित् आगते समये अस्य इतोपि रहस्य विमोचनं स्यात् भवतु नाम।
यद्यपि सर्वं स्पष्टमेव अत्र उक्तं, परन्तु अन्तिमा पङ्क्तिः यदस्ति भाष्ये कैयट् सन्दर्भपरा या पङ्क्तिः उक्ता, नाम न तु अञ्चतेः एव सः अर्थः, नाम अञ्चतेः एव नाम तर्हि अञ्चुधातुः यः वर्तते तस्मात् भिन्नः यः धातुः तस्यापि अयम् अर्थः स्यात् इति काचित् विवक्षा तत्र अस्ति, अथवा तादृशमेव भाष्ये प्रतिपादितम्, अथवा तस्य अभिप्रायः कश्चन भिन्नतया वर्तते। तदर्थं तु भाष्यम् एव द्रष्टव्यं भवतु। नाम सद्यः वयम् अग्रे गच्छन्तः स्मः। मूले कथयति अलुप्तनकारत्वान्ननुम्, एवं खलु, नाम प्रकृते लकारः नाम नकारः न लुप्तः, अतः नुम् न भवति। व्याख्याता अस्मिन् विषये पश्चात् कथयिष्यति। एवं खलु, क्रमभङ्गः कृतः अत्र कौमुद्याः पङ्क्तेः व्याख्यात्रा, तत्पश्चात् कथयिष्यति। अतः वयमपि तत्रैव द्रक्ष्यामः। व्याख्याता एतां पङ्क्तिं त्यक्त्वा प्राङ् इति अस्ति खलु अग्रे, प्राङ् प्राञ्चौ प्राञ्च, प्राङ् इति शब्दविषये आदौ कथयन् अस्ति। अतः अस्तु, वयं व्याख्यातुः श्रुत्वा व्याख्यातुः क्रमानुसारम् अग्रे गच्छामः। कदाचित् अधिकस्पष्टतायै तथा उक्तवान् स्यात्, पश्यामः। कथयति प्राङ् इति कथयति प्रपूर्वात् अञ्चतेः क्विनि का स्थितिः जायते, प्र अञ्च क्विन्, प्रकर्षेण पूजनम् अञ्चतेः अर्थः, एवं किल। प्रकर्षेण नाम अत्याधिक्येन पूजनम् इति अञ्चुधातोः अर्थो भवति। सम्यक् न लोपाभावे, नाम प्रकृतिपूजनम् इत्येव अर्थः इत्येव बुद्धौ स्थापयन्तु। न लोपाभावे प्राञ्च् इत्यतः सुबुत्पत्तिः। सम्यक्, न लोपः न जातः, कुतः, नाञ्चेः पूजायाम् इत्यनेन निषेधः उक्तः, अतः सुबुत्पत्तिः जायते। तर्हि प्राञ्च् सु आम्, प्रकर्षेण पूजनमिति कुतः उक्तं, नाम प्रपूर्वकः अञ्चुधातुः प्रयुक्तः, अतः प्रकर्षार्थः आयातः। प्र उपसर्गः तत्र प्रकर्षद्योतकः इति भावः। सम्यक्, प्रकर्षत्वं च तदेव, आधिक्यम् उत्कृष्टत्वम्। अस्तु, कथयति प्राङ् इति, नाम प्राङ् इति उदाहरणं तत्र सिद्ध्यति इति भावः। अग्रे कथयति प्रपूर्वकात् अञ्चतेः क्विन्। अस्तु, क्षन्तव्यः, अग्रिमां पङ्क्तिं पश्यामः। हल्यादिलोपः नाम प्राञ्च सु इत्यवस्थायां सोर्लोपः, संयोगान्तलोपः प्राञ्च इति, नाम ञ् इत्यत्र यः चकारः वर्तते तस्य लोपः। कथयति ततः अनुस्वारपरसवर्णनिवृत्तौ, एवं खलु, यतोहि नोपधः एषः धातुः, यः ञकारः तत्र श्रूयमाणः वर्तते सः तु तस्य नकारस्य अनुस्वारः भवति, अनुस्वारानन्तरं तत्र परसवर्णत्वं भवति। अतः तत्र उच्यते अनुस्वारपरसवर्णनिवृत्तौ नकारस्य कुन् प्रत्ययस्य कुः इति कुत्वेन नकारः इति भावः। एवं खलु, नकारस्य स्थाने ङकारः भवति, यथा पूर्वं सर्वत्र साधितं कृतमेव। प्राङ् इति रूपं प्रथमाविभक्तेः एकवचने अत्र सिद्धं भवति। सम्यक्, द्विवचने कथयति प्राञ्चौ, किञ्च पूर्वमपि प्राङ् इत्येव अस्माभिः साधितमिति भवन्तः स्मरेयुः, परन्तु तत्र न लोपः विहितः, नुमागमश्च कृतः। नुमः स्थाने आगतः ङकारः तत्र, अत्र तु धातौ एव विद्यमानः यः नकारः वर्तते तस्य स्थाने आगतः ङकारः क्विन् प्रत्ययस्य कुः इत्यनेन। सम्यक्, कथयति प्राञ्चौ इत्यत्र कथयति स्वाभाविकनकारस्य अनुस्वारपरसवर्णौ इति भावः। अत्र प्राञ्चौ इत्यत्र स्वाभाव्येन एव यः नकारः वर्तते, प्राञ्च औ, प्राञ्च औ, तस्य अनुस्वारो भवति, परसवर्णत्वं भवति, यतोहि नकारस्य तु लोपः अत्र न जातः वर्तते।
नाञ्चेः पूजायाम् इत्यनेन अनिदिताम् इत्यादिसूत्रस्य वादः कृतः वर्तते। एवं खलु। अतः प्राञ्च औ प्राञ्चौ इति रूपं सिद्धं भवति। बहुवचने अपि प्राञ्चः इति रूपं भवति। एवं खलु। सम्बोधने हे प्राञ्चौ हे प्राञ्चः। अस्तु, अधुना व्याख्याता तत्र कथयन् अस्ति। अलुप्तेति नाम प्राक्तनपङ्क्तिम् अधुना कथयन् अस्ति। मूले उक्तं खलु अलुप्तनकारत्वान्ननुं कथयति। उगितजां सर्वनामस्थाने धातोः इत्यत्र नलोपिनः अञ्चतेः एव ग्रहणात् नुं न। एवं खलु। उगिदचाम् उगित अचां तत्र अच् नाम कः? अञ्चूत् इति धातुः। परन्तु तत्र नलोपिनः ग्रहणं कृतं वर्तते। नाम अञ्च इत्यत्र नलोपः न श्रूयते। क्व उगितचाम् इत्यत्र नुं विधायके शास्त्रे अपि। अतः यत्र अस्य अञ्च धातोः नकारस्य लोपः जातः वर्तते तत्र एव नुम्। यत्र अस्य धातोः नकारस्य लोपः न जातः वर्तते तत्र तु नुं न। एवं खलु। अतः प्रकृते नुमः प्रसक्तिर्न भवति। तदेव कथति। ततश्च नकारद्वयश्रवणं न शङ्क्यम् इति भावः। नाम नकारद्वयस्य अत्र प्रवृत्तिः भवति इति न शङ्क्यं। नाम एकः धातौ विद्यमानः नकारः अपरश्च नुमालब्धः नकारः इति शङ्का तु न कर्तव्या। यतोहि अत्र नुमः प्रसक्तिरेव न भवति। कुतः? यतोहि अधुना अयं धातुः नाञ्चेः पूजायाम् इति सूत्रेण पूजार्थे गम्यमाने नलोपि नास्ति, नकारवान् अस्ति इति भावः। सम्यक् अग्रे कथयति। नलोपाभावात् अकारलोपो न इति। तत्र कथयन्नस्ति। शसादौ अचः इति लोपः न भवति इति। पूर्वम् अचः इति सूत्रं पठितं खलु अस्माभिः। लुप्तनकारस्य अञ्चतेः भस्य अकारस्य लोपः स्यात् इति उच्यते। तस्यापि प्रवृत्तिः तत्रैव यत्र तस्य नाम अञ्चधातोः नकारस्य लोपः जातः भवति। प्रकृतिपूजार्थे तु तस्य नाञ्चेः पूजायाम् इत्यनेन निषेधः उक्तः। अतः नकारलोपो न भवति। सम्यक्। तस्मात् अत्र अचः इत्यस्य सूत्रस्य प्रवृत्तिः अपि न भवति। शसादौ अचि अपि लोपस्य प्रवृत्तिः न भवति। अत्रैव च व्यत्यासः अस्ति। नाम शसादौ अचि परतः च व्यत्यासः वर्तते पूर्वं साधितरूपाणाम् अपेक्षया। पूर्वं तु द्वितीयाविभक्तेः बहुवचने किं रूपं साधितम् इति चेत् प्राचः। ततः सर्वत्र अजादिषु विभक्तिषु प्राचे प्राचः प्राचः प्राची प्राचां प्राचोः एवं रीत्या रूपाणि खलु साधितानि। अत्र तथा नास्ति। अत्र धातौ विद्यमानः यः नकारः तस्य श्रवणं शसादौ परतः अपि भविष्यत्येव। तदेव कथयन्नस्ति अग्रे। अचः इति सूत्रस्य अर्थं स्मारयन् कथयन्नस्ति व्याख्याता। लुप्तनकारस्य एव अञ्चतेस्तत्र ग्रहणात् इति भावः। लुप्तनकारः एव अञ्चुधातुः तत्र गृहीतो वर्तते। अतः सम्यक् एकं रूपं साधयित्वा प्रदर्शयति। प्राञ्च इति नाम द्वितीयाविभक्तेः बहुवचने इदं रूपं भवति यद्मूले उक्तं प्राञ्चः। कथयति प्र अञ्च अस् इति स्थिते सवर्णदीर्घे रूपमिति भावः। नाम सवर्णदीर्घे कृते सति इदं रूपं भवति इति भावः। ततः कथयति
नाञ्चेः पूजायां तर्हि सवर्णदीर्घे इति रूपं सिद्धं खलु, किमायातं प्राञ्चः इति बहुवचने। अग्रे किं कथयन् अस्ति तत् पश्यामः। नाञ्चेः पूजायाम् इति अनारम्भे, नाम इदं सूत्रं यदि नारभ्येत, कथयति सुटि नुमैव रूपसिद्धावपि, नाम सुटि परतः नुमा एव रूपसिद्धिः भवितुमर्हति खलु। प्राञ्चौ प्राञ्चः प्राञ्चं प्राञ्चौ इति पूर्वदेव रूपाणि वक्तुं शक्यानि खलु सम्बोधने च। कथयति शसादावचि नकारश्रवणं न स्यात्, नाम शसादावचि परतः नकारस्य श्रवणं तु न स्यात्। कुतः? अनिदिताम् इति लोपप्रसङ्गात्। अनिदितां हरोदः याः इत्यनेन लोपस्य तत्र प्रवृत्तिः स्यात्। अतः कथयति असर्वनामस्थानतया उगिदिचाम् इति नुमभावप्रसक्तेरिति बोध्यम्। एवं खलु, नाम असर्वनामस्थानतया, नाम शसप्रत्ययादारभ्य तु सर्वनामस्थानत्वं न भवति। अतः अचिपरतः तत्र भत्वं लभ्यते, अतः नुमपि तत्र न भवति। यद्यपि भत्वेन तथा प्रयोजनं न स्यात्, परन्तु उगिदिजां सर्वनामस्थाने इति उक्तं, तत्र अतः सर्वनामस्थानसंज्ञकः प्रत्ययः परतः अपेक्षितः, सः न लभ्यते। अतः नुमः अपि अप्रसक्तिः तत्र भवत्येव, यथा पूर्वं सर्वत्र पठितमेव, प्राचा प्राचे प्राचः प्राचः इत्येवं रीत्या। एवं खलु इति बोध्यम् इति अवगन्तव्यम्। अतः नाञ्चेः पूजायाम् इत्यत्र सर्वत्रापि अस्माभिः नकारस्य श्रवणं भवतु अथवा श्रवणं जायमानं भवति वाङ्मये प्रयोगेषु, तदर्थम् अयं निषेधः उक्तः खलु इति भावः भवतु। नाम तर्हि अन्यानि रूपाणि अपि प्रस्तूयमानानि वर्तन्ते प्राङ्भ्याम्। अयं तु तृतीया द्विवचनं प्रति गतवान्, ततः पूर्वं द्वितीया प्राञ्चं प्राञ्चौ प्राञ्चः सिद्धः, तृतीया प्राञ्चा प्राङ्भ्यां प्राङ्भिः, एवं रूपं सम्यक्। प्राङ्भ्याम् इत्यत्र विशेषः अस्ति, पश्यन्तु। कथयति व्याख्याता स्वादिषु इति पदत्वात्, स्वादिषु सर्वनामस्थाने इत्यनेन प्राञ्च इत्यस्य पदत्वं भवति खलु। कथयति चकारस्य संयोगान्तलोपे, संयोगान्तस्य लोपः इत्यनेन चकारस्य लोपः एव जायते। अनुस्वारपरसवर्णनिवृत्तौ, अनुस्वारोपि न तिष्ठति, परसवर्णम् अपि तत्र न भवति, नकारः लभ्यते। कथयति क्विन् प्रत्ययस्य कुः इति कुत्वेन ङकार इति भावः, ङकारः आयाति। एवं खलु, अतः प्राङ्भ्यां प्राङ्भिः एवं रूपाणि भवन्ति। कथयति इत्यादि इति मूले उक्तं खलु, इत्यादि। तर्हि बहुवचने किं? प्राङ्भिः। चतुर्थीविभक्तेः रूपाणि अपि कथयति व्याख्याता प्राञ्चे प्राङ्भ्यां प्राङ्भ्यः, पञ्चम्यां प्राञ्चः इति एकं रूपं ददाति, द्विवचने प्राङ्भ्यां प्राङ्भ्यः पूर्वदेव, षष्ठ्याः अपि रूपाणि सर्वाणि ददाति, प्राञ्चः प्राञ्चोः प्राञ्चां, सप्तम्याः रूपद्वयं ददाति, प्राञ्चि प्राञ्चोः इति। बहुवचने तावत् प्रकृते रूपत्रयं साधितं वर्तते। एवं खलु, किं तद्? प्राङ्क्षु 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 प्राङ्क्षु, एवं रीत्या त्रीणि रूपाणि वर्तन्ते। कः विशेषः? तत्र प्राङ्सु इति खलु स्थितिः वर्तते। अस्यां स्थितौ प्रथमं रूपं कथं लभ्यते? प्राङ्क्षु, तत् पश्यामः। कथयति णोः कुक् वाकुक् इत्यनेन विकल्पेन कुगागमः भवति। एवं खलु, का स्थितिः जाता? कस्य कुगागमः? कस्य? ङकारस्य। सूत्रमिदं सन्धौ पठितम् अस्ति, भवन्तः स्मरेयुः सम्यक्। अतः तत्र प्राङ्
सु। तदनन्तरम् अयं कुक् यः आगतः तस्य पश्यन्तु अग्रे गच्छति। चयो द्वितीया शरिपौष्करसादेरिति वाच्यमिति पक्षे खश्च बोध्यः, नाम विकल्पेन तस्य स्थाने खकारः भवति। कुगपि विकल्पेन इदं खत्वम् अर्थात् खकारोपि विकल्पेन, तर्हि किमायातं प्राङ् ख सु। अग्रे कथयति एवमिति। एवं पूजार्थे प्रत्ययं क्षन्तव्य भिन्नः विषयः अग्रे आरब्धः। तर्हि प्राङ्खषु नाम प्राङ्खसु इत्यवस्थायां षत्वं कर्तव्यम् आदेशप्रत्ययोः इत्यनेन। अतः षत्वे सति तत्र प्राङ्क्षु इति एकं रूपं लभ्यते। द्वितीयं रूपं यत्र चयोः द्वितीया शरिपौष्करसादेरिति वाच्यम् इति न भवति, तत्र प्राङ्क्सु सकारस्य षत्वं प्राङ्क्षु इति रूपं भवति। बहुवचने प्राङ्क्षु नाम यत्र कुगागमः न भवति यस्मिन् पक्षे, तस्मिन् पक्षे प्राङ्सु अर्थात् इणः परत्वात् तत्र इणकवर्गाभ्याम् इत्युक्तं खलु। कवर्गः अस्ति ङकारः, कवर्गात् परत्वात् सु इत्यस्य यः सकारः तस्य सकारस्य षत्वं भवति, प्राङ्क्षु इति रूपं तत्र सिद्धं भवति। एवं खलु। ततः उच्यते अग्रे नाम इदानीं प्राञ्च इति शब्दस्य तु विशेषः सम्पन्नः, तत्सदृशम् एव किमपि अग्रे कथयन् अस्ति। कथयति एवं प्रत्यङ्गादयः। एवं खलु, पूर्वं प्रत्यङ् इत्यादीनि रूपाणि साधितानि खलु। अञ्चुधातु सम्बन्धीनि यानि अपि रूपाणि एतावता अस्माभिः साधितानि, तत्र पूजार्थः यदि गम्यमानः वर्तते तर्हि तत्र पूजार्थे गम्यमाने एवमेव नाम प्राञ्च इत्यस्य यथा सिद्धिः कृता तद्वदेव तत्र अस्माभिः नलोपाभावः द्रष्टव्यः अथवा प्रतिपादनीयः। समीचीनं। ततः तदेव एवमिति इत्यस्य अर्थं कथयति, नाम मूले यदुक्तं, मूले किमुक्तम्, एवं पूजार्थे प्रत्यङ्गादयः कथयति। सुटि पूर्वदेवरूपाणि, नाम सुटि सर्वत्र पूर्वदेवरूपाणि, प्रत्यङ् प्रत्यञ्चौ प्रत्यञ्चः कथयति। शसादावचि प्रत्यञ्चः प्रत्यञ्चा प्रत्यङ्भ्यां, नाम सद्यः अधुनैव यथा रूपाणि अस्माभिः साधितानि, कस्य प्राङ् इत्यस्य शब्दस्य, प्राञ्च इत्यस्य शब्दस्य। एवं खलु। तर्हि तत्र प्रत्यङ् प्रत्यञ्चौ प्रत्यञ्चः सम्बोधनं हे प्रत्यङ् हे प्रत्यञ्चौ हे प्रत्यञ्चः। शसादौ परतः प्रत्यञ्चः, तृतीयायां प्रत्यञ्च प्रत्यङ्भ्यां, चतुर्थ्यां प्रत्यञ्चे, पञ्चम्यां प्रत्यञ्चः, षष्ठ्यां प्रत्यञ्चः, सप्तम्यां प्रत्यञ्चि, द्विवचने बहुवचने च यथायथं रूपाणि पूर्वदेव ज्ञातव्यानि, अर्थात् प्राञ्च इति शब्दपदे एव ज्ञेयानि, यतोहि अत्रापि पूजार्थः वर्तते अञ्चु इत्यस्य। अतः नाञ्चेः पूजायाम् इत्यस्य प्रवृत्तिः सर्वत्र अवगन्तव्या। सम्यक्। ततः अमूयञ्चः इति कथयति, पश्यन्तु। तर्हि अमूयङ् अमूयञ्चौ अमूयञ्चः अमूयञ्चम् अमूयञ्चौ अमूयञ्चः, द्वितीया बहुवचने अपि अत्र अस्य श्रवणं भविष्यत्येव।
पूर्वं तु अमु ईचः इति रूपं साधितं खलु, अत्र भेदः भविष्यति, यतोहि न लोपः न जातः अस्ति नाञ्चेः पूजायाम् इति कारणात्। अतः अमूयञ्चः, अमूयञ्च, अमूयञ्चे, अमूयञ्चः, अमूयञ्चः, अमूयञ्चि, इमानि मया केवलानि प्रथमाविभक्तेः एव रूपाणि साधितानि। अमूयङ्भ्याम्, अमूयङ्भिः इत्यादीनि अन्यत्र च विद्यमानानि रूपाणि प्राञ्च इति शब्दवदेव भवन्ति, तत्र नास्ति विशेषः। द्विवचनस्य एकं रूपं दत्तवान् अस्ति व्याख्याता, अमूयङ्भ्याम् इति, एवं खलु। एवमेव उदञ्च इत्यत्रापि उदङ् उदञ्चौ उदञ्चः, उदङ् उदञ्चौ उदञ्चः, उदञ्चे इत्यतः एकवचनस्यैव वदामि। तृतीयायाम् एकवचने उदञ्चा, चतुर्थी उदञ्चे, पञ्चमी उदञ्चः, षष्ठी उदञ्चः, सप्तमी उदञ्चि। सम्यक्। भ्यामि परतः एकम् उदाहृत्य दर्शयति, उदङ्भ्याम् इत्यादि ज्ञेयं, नाम इत्यादीनि अन्यानि रूपाणि अत्र नाम तदेव प्राञ्च इति नाम इत्यस्य इति शब्दवत् एव अन्यानि अपि रूपाणि अत्र अस्माभिः अवगन्तव्यानि इति भावः। समीचीनम्। अतः अत्र एवं भवति कश्चन विशेषः। अस्तु, नाञ्चेः पूजायाम् इत्येतस्य विषयः अत्र भवति सम्पन्नः। चिन्तयामि अञ्चु धातुसम्बद्धः विषयः अपि अत्र सम्पन्नः भवति। इदानीम् अग्रे धात्वन्तरं स्वीकृत्य रूपसिद्धिः अस्ति दर्श्यमाना। स्मः चकारान्तेषु एव इतोपि चकारान्तानां विवरणम् इतोपि सम्पन्नतां न गतं वर्तते। अस्तु, तत्र किं कथ्यते चेत्, कथयति व्याख्याता, इङ्गितं करोति, कृञ्चकौटिल्य इति मूले पश्यन्तु। कृञ्चकौटिल्य अल्पीभावयोः, कौटिल्याल्पीभावयोः, नाम कौटिल्यार्थे अल्पीभावार्थे च अयं धातुः भवति। कः? कृञ्च इति धातुः। सम्यक्। तत्र कथयति अग्रे, नलोपाभावोऽपि, तद् अग्रे वदिष्यति, परन्तु ततः पूर्वं मूले किमपि उक्तं खलु, तत् पश्यामः। अस्य ऋत्विक् आदिना नलोपाभावोऽपि निपात्यते। आं, तद्विषये एव कथयति। ऋत्विक् आदिना, नाम ऋत्विक् इत्यादि सूत्रं यद् वर्तते, कथम् अस्ति तत् सूत्रं पठितं खलु अस्माभिः पूर्वं। ऋत्विक् दद्रिक् स्रग् दिगुषणिगञ्च युजुकृञ्चाञ्च इति, एवं किल। ऋत्विक् दद्रिक् स्रग् दिगुषणिगञ्च युजिकृञ्चां, सत्यं, कृञ्चित्, एवं रीत्या तत्र पठितः खलु अयं धातुः। तत्र नकारश्रवणं दृश्यते। अतः नलोपाभावः तत्सूत्रे निपातनवशात् अत्र साधनीयः इति भावः। एवं खलु। कथयति, अनिदिताम् इति, नाम एतां पङ्क्तिं स्पष्टीकुर्वन् व्याख्याता अग्रे कथयति, अनिदिताम् उपधाय, अनिदितां हलु उपधायाः क्ङिति, अनिदितां हरुपधायाः क्ङिति, कथयति इति नलोपाभावः, नाम तेन नलोपो न भवति इति भावः। अस्तु, अग्रे निरुपपदात् क्विन्नपि निपात्यते इत्यर्थः। एवं खलु। नाम तत्र उपपदत्वं नास्ति प्रकृते,
अतः प्रकृते क्विनः अपि निपातनं क्रियते। निरूपपदत्वात् नाम अत्र पूर्वपदत्वेन उपपदत्वेन किमपि न स्वीक्रियते। तस्याम् अवस्थायां क्विन् इति प्रत्ययः अपि तेनैव सूत्रेण निपात्यते। केन? ऋत्युददृक्सगद्दिगुष्णिगञ्च कथयति। सति तु न लोपे नकारो न श्रूयेत। यदि नकारलोपः नाम अनिदितां हलोपधायाः किङिति इत्यनेन नकारस्य नाम तत्र तस्य यदि प्रवृत्तिः अभिष्टा स्यात् तर्हि सूत्रे अपि तत्र न लोपतया एव निर्देशः क्रियेत। सूत्रे नकारः न श्रूयेत। कथयति उदिजाम् इति नुमः सर्वनामस्थाने अप्यप्रवृत्तेः। सर्वनामस्थाने प्यप्रवृत्तेः। उदिजाम् इति नुमः नाम इत्यनेन यः नुम् तत्र विधीयते उच्यते सर्वनामस्थाने अपि, सर्वनामस्थाने परतः अपि अप्रवृत्तेः नाम प्रवृत्तिः न भवति इति। तथा नास्ति किं स्वारस्यं? पूर्वं किमुक्तवान्? अनिदिताम् इति न लोपाभावः निरूपपदात् क्विन्नपि निपात्यते इत्यर्थः। अस्तु। सति तु नकारलोपे नकारो न श्रूयेत। सम्यक्। अस्तु। नाम नकारस्य श्रवणं न भवति। अवगतम्। अग्रे गच्छति उदिजाम् इति नुमः सर्वनामस्थाने अपि अप्रवृत्तेः। उगितजां सर्वनामस्थाने अधातोः। सर्वनामस्थाने परतः तु उगितजाम् इति प्रवर्तते एव खलु। तर्हि प्रकृते प्राञ्च इत्यत्र अस्माभिः न लोपः कथं वारितः पूर्वम् उगितजां सर्वनामस्थाने इत्यनेन? सत्यं न लोपिनः अञ्चतेः एव ग्रहणं तत्र भवति। परन्तु सः तु विषयः अञ्चुधातोः विषये वर्तते। एवं खलु। उगितजाम् अञ्चु नाम अत्र अयं धातुः यः वर्तते कः? सत्यं सत्यं स्पष्टम्। इदानीं स्पष्टा मम स्पष्टा। अधुना भवद्भिः तु पूर्वमेव गृहीता स्यात् एषा पङ्क्तिः। निमित्तं नास्ति खलु। यदि उगितचाम् इत्यत्र कृञ्चधातोः परिगणनमेव नास्ति। एवं खलु। कृञ्च उगितस्ति वा? न खलु। अचाम् अच धातुः भिन्नः एषः वर्तते। अतः सर्वनामस्थाने परतः अपि अत्र उगितजां सर्वनामस्थाने इत्यनेन सूत्रेण नुम् न भवति। कुतः? उगितजाम् इति सूत्रे निमित्तानि एव न सन्ति इति भावः। सम्यक् इति एषा पङ्क्तिः अपि स्पष्टा। अग्रे गच्छामः। वस्तुतस्तु स्वाभाविकज्ञोपधस्य एव धातुपाठे निर्देशात् नाम प्रकृते अयं यः धातुः वर्तते कृञ्च इति तस्य धातुपाठे स्वाभाविकतया एव ञोपधत्वं वर्तते। तदेव कथयति स्वाभाविकज्ञोपधस्य एव ञकारः च वर्गपञ्चमः ञकारः उपधा यस्य सः ञोपधः तस्य एव धातुपाठे निर्देशात् नाम कृञ्च इति धातुः ञोपधः एव धातुपाठे निर्दिष्टः वर्तते इति कारणात् नलोपस्य अत्र प्रसक्तिरेव नास्ति। नाम नलोपः यः अत्र वर्तते तस्य प्रकृते प्रसक्तिरेव न भवति। एवं खलु। कथयति अत एव परेश्च घाङ्कयोः नाम नलोपः केन? अनिदितां हलोपधायाः इति। यतोहि तेन नकारस्य लोपः क्रियते न तु ञकारस्य लोपः क्रियते। परन्तु अत्र जिज्ञासा भवतां स्यात् का? भोः न लोपः
नाम अत्र विद्यमानः यः ञकारः किं सः नकारस्य अनुस्वारः अनुस्वाराच्च परसवर्णत्वेन न लब्धः वर्तते वा? यदि न लब्धः वर्तते तर्हि तत्र किं प्रमाणं? तद्विषये प्रायः अग्रे कथयन् अस्ति। अत एव परेश्च गहाङ्गयोः इति सूत्रं कथयति। इति सूत्रे भाष्ये कृञ्च इत्यत्र चकारे परे एवं खलु चोः कुः इति कुत्वमाशङ्क्य ऋत्विग् इत्यादिसूत्रे कृञ्च इति निपातनां कुत्वं न इत्युक्तं सङ्गच्छते। एवं खलु तत्र कुत्वं न भवति। कुतः? निपातनवशात्। यतोहि तत्र कृञ्च इत्यत्र चकारे परे कृञ्च चकारः परतः भवति खलु। चोः कुः इत्यनेन कुत्वं। तर्हि चवर्गः कः वर्तते? चच जच ञकारः चवर्गः वर्तते। एवं खलु तस्य स्थाने कुत्वं कख गग ङकारः प्राप्नुयात्। कृञ्च कृञ्च इति स्यात्। कथयति कुत्वमाशङ्क्य ऋत्विगादिसूत्रे कृञ्च इति निपातनात् कुत्वन्नेत्युक्तं सङ्गच्छते। कृञ्च इत्यत्र ञकारोपधत्वं तत्र निपातितं वर्तते। तन्निपातनवशात् कुत्वं न भवति इति भाष्ये उक्तं। तद्विवरणमपि अतः एव सङ्गच्छते। कुतः? यतोहि मूलतः एव अयं धातुः ञोपदः वर्तते इति भावः। एवं खलु अग्रे कथयति। यदि तु नस्य अनुस्वारपरसवर्णाभ्यां ञकारो निर्दिश्येत, नाम प्रकृतधातुः अपि मूलतः नकारः अस्ति, तस्य स्थाने अनुस्वारः क्रियते, तस्य स्थाने परसवर्णत्वविधानं क्रियते, तर्हि तस्य चोः कुः इति कुत्वप्रसक्तिरेव नास्ति। तदनन्तरं तु चोः कुः इत्यनेन कुत्वमेव न प्रवर्तते। कुतः? यतोहि कुत्वदृष्टौ तत्र ञकारः एव न आगतः वर्तते अनुस्वारद्वारा परसवर्णद्वारा च असिद्धत्वं पुरस्कृत्य। एवं खलु प्रसक्तिरेव नास्ति इति तदसङ्गतिः स्यात्। नाम तदसङ्गतिः नाम भाष्ये उक्तस्य सिद्धान्तस्य अथवा भाष्ये उक्तस्य विषयस्य असङ्गतिः स्यात्। भाष्यं तु असङ्गतं न भवितुमर्हति। अस्माभिः भाष्यानुरूपं तत्र व्याख्यानं कर्तव्यं। कथयति कुत्वे कर्तव्ये परसवर्णस्य असिद्धत्वात् इत्यास्तां तावत्। तदेव उक्तः एव अधुनैव मया अयं विषयः। यदि तत्र नकारः एव स्यात् तर्हि कुत्वे कर्तव्ये तु तत्र परसवर्णत्वमेव नास्ति। तत्र तु मूलतः नकारः एव अस्ति। नकारश्च चवर्गेण अन्तर्भवति। चवर्गस्य कुत्वं कर्तव्यं वा? न खलु। अतः भाष्यस्य एतत् स्थलं विज्ञाय एतत् स्थलं दृष्ट्वा इत्थं विज्ञायते यत् प्रकृते धातौ यः विद्यमानः ञकारः वर्तते सः तत्र मूलतः तत्र अस्ति इति। एवं खलु। नाम इदमपि प्रमाणं भवति यत् अत्र ञकारः ञोपधत्वम् एव अस्य धातोः वर्तते। एवं खलु उक्तं खलु। वस्तुतस्तु स्वाभाविक उपरि नाम अस्य विचारस्य आरम्भसमये उक्तवान् खलु। वस्तुतस्तु स्वाभाविक ञोपधस्य एव धातुपाठे निर्देशात् न लोपस्य अत्र प्रसक्तिरेव नास्ति इति। तथापि ऋत्विक् इत्यत्र निपातनवशादपि ञलोपा नाम तत्र ञ इत्यस्य लोपः न भवति इति युक्तिद्वयमत्र आश्रितं। भाष्ये उक्ता युक्तिः अपि प्रबला अस्ति एव। निपातनयुक्तिः अपि स्वीकर्तुं शक्यते। कथञ्चित् ञकारः अत्र अनिदिताम् इत्यस्मात् लोपं न प्राप्नोति इत्येव अत्र सिद्धान्तप्रतिपादने स्वारस्यं वर्तते। सम्यक्। इत्यास्तां तावत् नाम अलमेतेन विचारेण अग्रे गच्छामः। सम्यक् कथयति। नोपधत्वम् अभ्युपेत्य आह। नाम नोपधत्वं प्रकृते नोपधत्वम् अभ्युपेत्य आह। कृङ् इति किमुक्तं मूले?
कृञ्चौ कृङ्भ्यां नाम नोपधत्वं प्रकृते अस्य वर्तते एव नकारस्य यत्र लोपः न भवति एवं खलु। यतोहि पूर्वं किं तत्र नाम मूले तु किमुक्तम् अस्ति, अस्य ऋत्विग् आदिना न लोपाभावोऽपि निपात्यते, नाम नकारस्य लोपस्य अभावः निपात्यते। दीक्षितः अत्र मूलतः नकारः अस्ति, तस्य अनुस्वारात् परसवर्णवशाच्च ञकारः लब्धः वर्तते इति प्रतिपादयति। परन्तु वस्तुतस्तु इत्यादि उक्त्वा बालमनोरमाकारेण तु ञोपधत्वमेव अस्य प्रतिपादितं वर्तते इति भावः। अस्तु, तर्हि नोपधत्वं पुरस्कृत्य न उभयथापि रूपेषु कदाचित् भेदः न स्यात् इति चिन्तयामि। पश्यामः कथयति कृङ् इति तत्र धातुः कः, कृञ्च् इति वर्तते। कृञ्च् इत्यस्मात् सुप्रत्ययः कथयति हल्ङ्यादिलोपे, नाम सु इत्यस्य लोपः भवति, हल्ङ्याभ्यो दीर्घात् सुतिस्पृक्तं हल्। संयोगान्तलोपः कृञ्च् इत्यत्र चकारः यः वर्तते तस्य लोपः भवति। चकारः यदि लुप्तः तर्हि निमित्तापाये नैमित्तिकस्याप्यपाये सति तत्र तन्नाम नकारस्य अनुस्वारोऽपि न तिष्ठति, परसवर्णत्वमपि न तिष्ठति, नकारः तथैव तिष्ठति दीक्षितमते। अस्तु, कृन् इति आयातं कथयति नकारस्य क्विन् प्रत्ययस्य कुः इति कुत्वं कृङ् इति रूपं सिद्धं भवति। एवं खलु इति तत्र प्रथमाविभक्तेः एकवचने। यदि स्वाभाव्येन अत्र ञकारमेव स्वीकुर्मः तर्हि का व्यवस्था, क्विन् प्रत्ययस्य कुः एवं खलु। तर्हि तत्र नाम भाष्यस्य नाम एकः विचारः, यद्यपि अत्र नोक्तः, भाष्ये तत्र स्वाभाव्येन ञकारः अत्र भवति इति प्रतिपादितं खलु, तर्हि नकारः नास्ति इति। तर्हि नाम किमुच्यते, क्विन् प्रत्ययस्य इत्यनेन क्विन् प्रत्ययान्तः यस्मात् तस्य कवर्गान्तादेशः स्यात् पदान्ते। तर्हि ञकारः अत्र पदस्य अन्ते लभ्येत, तस्य स्थाने तर्हि केन आगम्येत? अनुनासिकत्वात् वस्तुतः ङकारेण एव आगन्तव्यम्। यथा नकारस्य स्थाने ङकारः आगच्छति खलु, तद्वत् अस्य ञकारस्य स्थाने अपि ङकारत्वेन एव आगन्तव्यं, नाम उभयथापि एकमेव रूपमत्र लभ्येत कृङ् इति। अतः प्रायः दोषः नास्ति। परन्तु सिद्धान्तस्य केन पथः अत्र आगन्तव्यम् इत्यत्र मतभेदः भवितुम् अर्हति। न ञोपधत्वमेव भाष्यप्रामाण्यं स्वीकर्तव्यम्, अथवा अत्र विद्यमानस्य नाम नोपधत्वमेव अस्य स्वीकर्तव्यं, परन्तु निपातनवशात् नाम ऋत्विक् इत्यत्र निपातनवशात् प्रकृते अस्य न लोपाभावः प्रतिपादनीयः इति मम भाति। अस्तु, अग्रे कथयति अत्र प्रथमैकवचने भ्यामादावपि कुत्वं निपातनादेव न भवति इति। एवं खलु। अस्तु, अत्र क्रमशः गच्छामः। प्रथमाविभक्तेः एकवचने तर्हि कथं रूपं, कृञ्चौ इति दत्तं मूले, कृञ्चौ कृञ्चः। सम्बोधने हे कृङ्, हे कृञ्चौ, हे कृञ्चः एवं खलु। नाम कश्चन पक्षिविशेषः, तस्य कृते अयं व्यवहारः भवितुम् अर्हति। सम्यक्। इतः अग्रे नाम प्रथमा एकवचने भ्यामादौ इति या व्याख्यायां पङ्क्तिः वर्तते, तत्पङ्क्तेः विषये अथवा ततः अग्रिमं समन्वयनं पठनं वा वयम् अग्रिमे पाठे करिष्यामः। अद्य तावत् तदेव, नाम अत्रैव पाठोपसंहरणं क्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः चतुष्षष्टितमः पाठः अथवा चतुष्षाष्टः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।